सर्व जगतामीशो जगदाधार कारको जगती जनको वंदे पार्वती परमेश्वरो साते भवतु सुप्रीता देवी शिखरवासिनी उग्रेण तपसा लब्धो यया पशुपतिः पतिः अज्ञान्तिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अस्मिन् कार्यक्रमे समुपस्थितान् गुरुन् अवलोक्य मदीया सैव स्थितिः अस्ति यथा भीष्म पितामहस्य किंबा द्रोणाचार्यस्य सम्मुखे अर्जुनस्य स्थिति आसीत्। अस्माकं पूज्यः गुरुचरणः आचार्य श्रीकृष्णशर्माणा येषां ज्ञानसिञ्चने नैव अद्य अहं यत्किमपि अस्मि एतेषाम् आशिषा प्रोत्साहनेन अस्मि। ते गुरुभः साक्षात् मम सम्मुखे उपस्थिताः सन्ति, तेषां सम्मुखे मदीयं व्याख्यानं भविष्यति इति मम कृते तु गौरवाय अस्ति, तथापि वाचः अग्रे निस्सरन्ति। अस्माकं मन्ये गुरुसदृशाः सन्ति आचार्य किशोरपाढी महोदया, एते गुरुकल्पाः सन्ति, तथापि एते प्रत्यहम् अस्मान् प्रेरयन्ति। एतादृशानां महापुरुषाणां सम्मुखे अद्य मदीयं व्याख्यानम् अस्ति। यथा च मया उक्तम्, अस्मिन् कार्यक्रमे अस्माकं सर्वेषां पितामहभूताः सन्ति राष्ट्रियतिरुपतिविद्यापीठस्य पूज्याः कुलपत्यराः आचार्य हरिकृष्णशतपथीमहोदयाः। एतेषाम् इदानीं यद् मदीयं यद् मया व्याख्यानं श्रुतं, मदीयं जीवनं सार्थकं जातम् इति, एतेषां वाचि यत् औदार्यम् आसीत्, यत् प्रेरणम् आसीत् कदाचित् संस्कृतस्य अभिवर्धनाय सर्वेषां कृते मार्गदर्शकं सेत्स्यति इति। अस्माकं गौरवं वर्तते यत् एतादृशाः प्रेरकाः महान्तः अस्माकं मध्ये विराजन्ते इति अस्माकं कृते महता प्रमोदाय वर्तते। सर्वेऽपि पूज्याः एव सन्ति, यथा च भवद्भिरेव उक्तं कालः अधिकः नास्ति, अतः सर्वेषां चरणारविन्देषु प्रणतिं प्रणिपत्य अहं साक्षात् विषयम् उपस्थापयामि। मान्याः संयोजकमहोदयेन कृदन्त विमर्श इति विषयः मह्यं प्रदत्तः वर्तते। इदानीं गुरुचरणाः सन्ति, तत्र साङ्ख्यस्य इति आचार्याः न्यायस्य इति आचार्याः न्यायशास्त्रे उक्तम् अस्ति, कस्यचिदपि विषयस्य प्रवर्तनात् प्राक् उद्देश्यलक्षणपरीक्षेति विचारः आवश्यकः। तथैव अद्य प्रत्ययस्य विषये यदि चर्चा करिष्यते अस्माभिः, तदा तत्र प्रत्ययः नाम कः इति नूनम् अस्माभिः विचारणीयः। तत्र भगवान् भाष्यकारः ब्रूते लघ्वर्थं हि संज्ञाकरणं प्रत्ययो इति न लघु, अतः महती चेयं संज्ञा अन्वर्था संज्ञा यथा विज्ञायेत, इत्थञ्च प्रत्यायते इति प्रत्ययः कर्मसाधना। प्रत्यायते यः सः प्रत्ययः कर्म, प्रत्यायते इति प्रत्ययः कर्तृसाधना, प्रत्यायते यः सः इति कर्मसाधना, उभयविध साधना प्रत्ययशब्दः वर्तते। प्रत्ययपदार्थः कः इति जिज्ञासायां सर्वप्रथमं भगवतः पाणिने सूत्रद्वयम् अचिरमेव सास्मर्यते, तद्धि सूत्रं प्रत्ययः परश्च इति। एतद्वयं सूत्रम् अष्टाध्याय्याः तृतीय अध्यायस्य वर्तते, आपञ्चम परिसमाप्तिरधिकारः। अर्थात् इत आरभ्य पञ्चमाध्यायपर्यन्तं
एतद्वयस्य सूत्रस्य अधिकारः भवति। अतः इत आरभ्य पञ्चमाध्यायन्तं यावत् सर्वे प्रत्ययाः उक्ताः सन्ति। अतः भाष्यकारः वदति यत् प्रत्ययस्य विशिष्टः कश्चन अर्थः भवति। प्रत्यायति प्रकृत्यर्थान्तरं बोधयति इति प्रत्ययः, यद्यपि प्रकृते अपि कश्चन अर्थः भवति, प्रत्ययस्यापि कश्चन अर्थः भवति, परञ्च प्रत्ययसम्बलितेन प्रकृत्या यः कश्चित् अर्थः भवति स विशिष्टः अर्थः भवति। अतः भाष्यकारः ब्रूते न केवला प्रकृतिः प्रयोक्तव्या नापि केवलः प्रत्ययः, किं तर्हि सप्रकृतिकेन। सप्रकृतिकेन यद् उच्यते तदेव पदं तदेव परिनिष्ठितम् उच्यते। परिनिष्ठितं नाम किमिति जिज्ञासायां श्रीमता महावैयाकरणे नागेशभट्टेन लव शब्देन्दुशेखरे उक्तम् अप्रवृत्त नित्य विद्युद्देश्यतावच्छेदकानाक्रान्तत्वं परिनिष्ठितत्वं, पूर्णजनकतावच्छेदकत्वं परिनिश्चितत्वम्। अतः यावत् परिनिश्चितं पदं न स्यात् तावत् विशिष्टः अर्थः, स्पष्टतरः अर्थः, अभिव्यक्ततरः अर्थः लोकेषु न बुध्यते इति। अतः लोके अभिव्यक्ततरः अर्थः बुद्धे एतदर्थं प्रकृतिप्रत्ययसम्बलितं पदमेव अस्माभिः प्रयोक्तव्यम् इति। भर्तृहरिणापि वाक्यपदीये उक्तम् यद्धात्वादीनां विशुद्धानां लौकिकोऽर्थो न विद्यते, कृत्तद्धितानामर्थश्च केवलानाम् अलौकिकः, प्राग् विभक्तेस्तदन्तस्य तथैवार्थो न विद्यते इति। अतः प्रत्ययस्य प्रयोगः आवश्यको भवति। अत्र प्रत्ययः कतिविधः इति विषये चर्चा इतः प्राग् जाता। अस्माकं सभापति महोदयाः तेषां यद् व्याख्यानम् आसीत् तत्र प्रत्ययस्य महत्वं तैः उरुडीकृतमेव। प्रकृतिर्द्वेधा भवति, प्रातिपदिकं धातुश्च, प्रातिपदिकं नाम धातु प्रत्यय प्रत्यान्तव्यतिरिक्तम् अर्थवच्छब्दस्वरूपमिति, तथा हि सूत्रम् अर्थपदधातुर प्रत्ययः प्रातिपदिकमिति। प्रातिपदिकेभ्य सुप्रत्यय स्त्रीप्रत्यय तद्धितप्रत्ययश्च विधीयन्ते। एवं च यत् द्वितीया प्रकृतिः धातुः वर्तते तस्मात् तिङ्प्रत्ययः कृत्प्रत्ययः किञ्च सनादिप्रत्ययाः विधीयन्ते इति। अत एव प्रत्ययः तत्र प्रत्ययः कः इति जिज्ञासायां प्रकृत्यव्यवहितोत्तरवर्तित्वं प्रत्ययत्वं, प्रकृतिः का प्रत्याव्यवहितपूर्ववर्तृत्वं प्रकृतित्वम् इत्युक्तं। नागेशभट्टेन लव शब्देन्दुशेखरे तु प्रत्ययविधावुद्देश्यतावच्छेदकाक्रान्तत्वं प्रकृतित्वमुक्तमिति। अतः धातुभ्यः ये प्रत्ययाः भवन्ति तत्र तिङ् इति एकविधः प्रत्ययः, कृच्च द्वितीयः प्रत्ययः वर्तते। तिङ् विषये यथा तिप्तस्थि इत्यारभ्य महिङ्गान्तम् एकविंशति अष्टादशलादेशाः तिङ् इति प्रत्याहारेण बोध्यन्ते। एतेभ्य अष्टादशप्रत्ययेभ्य भिन्न धातोर्विहिता ये प्रत्ययाः ते कृत् प्रत्ययाः उच्यन्ते, तथा हि सूत्रं क्रीडा तिङ् इति। धात्वधिकारे प्रोक्ताः तिङ् भिन्नाः ये प्रत्ययाः ते कृत्संज्ञकाः भवन्ति इति सूत्रार्थः। यथा च तिङ् प्रत्ययस्य सामान्यतया त्रिविधः अर्थः कर्तृ कर्म भावः, तथा हि सूत्रं लः कर्मणि च भावे चाकर्मिकेभ्य इति। लकाराः सकर्मकेभ्यः कर्तरि कर्मणिषु, अकर्मकेभ्यः भावे कर्तरिषु। अर्थात् तिङ् प्रत्ययस्य यथा सामान्यतया त्रिविधः अर्थः भवति तथैव कृत् प्रत्ययस्यापि सामान्यतया त्रिविधः अर्थः भवति। तत्र एकः अर्थः भवति कर्तृ कर्ता, द्वितीयः अर्थः कर्म, एवं च
तृतीय अर्थ भवति तत्र भाव इति। एतेषु त्रिष्वपि अर्थेषु कृत् प्रत्ययः प्रयुज्यन्ते इति। तत्र सामान्यतया यथा च उद्देश्य उत्सर्गापवादन्यायेन भगवता पाणिनिना उत्सर्गसूत्रं व्याहृतं कर्तरिकृत् इति। कर्तर्थे कृत् प्रत्ययः भवति इति सूत्रार्थः। परञ्च एते सामान्यशास्त्राणि एतानि वर्तन्ते एत भिन्नाः ये कृत् यत्र खलर्थाः प्रत्ययाः सन्ति ते अपवादभूताः प्रत्ययाः सन्ति। एवं च अपवादशास्त्रेण उत्सर्गशास्त्रं बाध्यते। एतेन एतेभ्यः कृत्य खलर्थप्रत्ययव्यतिरेकेभ्यः ये भवन्ति त एव कृत् प्रत्ययः उच्यन्ते इति कर्तरिकृत्सूत्रस्य अर्थः भवति। अतः कृदन्तप्रकरणेषु सर्वप्रथमं कृत्यप्रत्ययस्य प्रयोगः कृतः अस्ति। कृत्या इत्यधिकारसूत्रं वर्तते। इत आरभ्य णवुल् त्रिचौ इत्यतः प्राक् यावन्तः प्रत्ययाः विधीयन्ते ते सर्वेऽपि प्रत्ययाः कृत्यसंज्ञकाः भवन्ति। इत्थञ्च कृतप्रत्ययेषु अपि अवान्तर केचन भेदाः वर्तन्ते। तत्र कश्चन भेदः कृत्यसंज्ञकः वर्तते। अतः इदानीं विचारः क्रियते यत् कृत्यप्रत्ययस्य प्रयोगः कस्मिन् अर्थे भवति इति। तदा तस्मात् पूर्वं सूत्रम् अस्ति भावकर्मणो। भावकर्मणो इति सूत्रं तत्र अनुवर्तते। तेन अर्थः भवति कृत्यखलर्था भावकर्मणो एव स्युः। अर्थात् भावे अर्थे कृत्यप्रत्ययस्य प्रयोगः, कर्मणि अर्थे कृत्यप्रत्ययस्य प्रयोगः भवति इति सामान्यः अर्थः। पुनश्च जिज्ञास्यते यत् भावे कर्मणि तु भवत्येव, परञ्च अर्थान्तरे स्वपि क्व भवति इति। तत्र अन्यत् सूत्रं स्मर्यते, प्रेषाति सर्ग प्राप्त कालेषु। अर्थात् प्रैषे अर्थे, विध्यर्थे एवं च तत्र प्राप्तकाले अर्थे एते कृत्यप्रत्ययाः व्यभिह्रियन्ते इति। प्रैषा दिदि अतिसर्ग कामचारानुज्ञ एवं च यथा प्राप्त एतेषु त्रिषु अर्थेषु कृत्यप्रत्ययानां प्रयोगः भवति। आचार्यप्रवरैरुक्तं यत् एट्टिङ्ग् वाक्यं वर्तते, अर्थात् एकतिङन्तं मुख्यं वाक्यं भवति। एतेन पचति भवति इत्यादौ तिङन्तद्वये सत्यपि न तत्र दोषः। एकतिङार्थ मुख्य बोधकत्वम् इति नागेशभट्टेन लौ शब्देन्दुशेखरे उक्तं। तत्र एकस्य तिङर्थस्य प्रामुख्यं भवति, इतरस्य तत्र विशेषणत्वं भवति। अतः यदि वाक्ये एकाधिकं तिङन्तम् अपि पदं स्यात् तथापि अतिव्याप्तिदोषो न सङ्गते इति। अत एव पचति भवति इत्यत्र पाक कर्त एवं च भवति क्रिया इति बुध्यते। पाककर्त्रिका वर्तमानकाले उत्पत्त्यनुकूलो व्यापारः इति शाब्दिकमन्येन अर्थबोधः जायते। तथैव विधिलिङ्गे एवं च लोटलकारे यथा प्रयोगः भवति तस्मिन्नेव अर्थे कृत्यप्रत्ययस्य प्रयोगः कर्तुं शक्यते इति प्रेषाति सर्ग प्राप्तकालेषु इति सूत्रेण अस्माभिर्ज्ञायते इति। परञ्च एतदस्माभिर्ध्यातव्यं लोट्लकारस्य विधिलकारस्य प्रयोगस्तु कर्तृवाच्येऽपि कर्तुं शक्यते, कर्तर्यर्थेऽपि कर्तुं शक्यते, कर्मणि अपि कर्तुं शक्यते, परञ्च कृत्यप्रत्ययस्य प्रयोगः कर्तरि कर्तुं न शक्यते इति, यतो हि भावकर्मणो इत्यस्य अधिकारः आगच्छति। अतः यदि कृत्यप्रत्ययानां प्रयोगः करिष्यते चेत् तदा कर्मणः उक्तता स्यात्। कर्मणः अतिरिक्तानाम् अन्येषां सर्वेषां कारकाणाम् अनुक्तता स्यादिति अस्माभिर्ध्यातव्यमिति।
अतएव यदा कदाचित वाक्यस्य प्रयोग अस्माभिः क्रियते छात्रद्वा क्रियते तदा एतन्नूनं ध्यातव्यं यत् कृत्य प्रत्ययस्य प्रयोगः भवति चेत् तदा कर्तरि प्रथमा विभक्ति नकार्या कर्तर तृतीया षष्ठी वा विभक्ति कार्या इति अत्र क्वचिच्च वाक्ये कर्तृपदः अध्याहारलभ्यो भवति अतएव अस्माकं श्रुतिवाक्ये अस्ति स्वाध्यायो अध्येतव्यः स्वाध्यायो वेदः अत्र स्वाध्याय कर्म वर्तते कर्मण अनुसारम अध्येतव्य इति तत्र एकवचने पुलिंगे प्रयोग अस्ति कर्तृपदः अत्र अध्याहार लभ्य अस्ति अतीव अस्माभिः त्वया मया सर्वे स्वाध्यायो अध्येतव्य इति यदि अत्र अध्येतव्य इति तद्यत् प्रत्ययस्य प्रयोग क्रियते चेत् तदा कर्तर् तृतीया एव भवितुम् अर्हति अथवा कदाचित् षष्ठी विभक्ति भवितुम् अर्हति तत्र प्रथमा विभक्ति कदापि न भविष्यति यतो हि कर्मणः उक्तत्वात् इतरेषाम् अन्येषाम् सर्वेषामपि कारकाणाम् अनुक्तता भवति इति अतः अनुक्ते करणे कर्तर् च तत्र कर्तृकरणयोस्तृतीया इति सूत्रेण तृतीया विभक्तिर्जायते इति अन्यदपि छान्दोग्यश्रुतिः अस्माभिः श्रूयते आत्मा वारे द्रष्टव्यः मन्तव्यः निदिध्यासितव्य इति अत्रापि तव्यत् प्रत्ययः वर्तते कर्मणि अर्थे अस्माभिः आत्मा द्रष्टव्य श्रोतव्यः मन्तव्यः निदिध्यासितव्य इति इत्थम् अस्माभिः कर्तृपदः सत्पदं तत्र अध्याहार्यं वर्तते अतएव विधि वर्तते एतद् विधिवाक्यं वर्तते अर्थात् नूनम् अस्माभिः आत्मा चिन्तनीयः आत्मानाम् आत्मविषये अस्माभिः चिन्तनं कार्यमिति अभिप्रायः वर्तते यथा चिदानीं जिज्ञासा भवति यत् कृत्यधिकारे तेषां कतिपय तत्र कियन्तः प्रत्ययाः सन्ति तदा तत्रैव उक्तम् अस्ति तव्य अर्य केलिमर् यत् क्यप् यत् एते प्रत्ययाः कृत्संज्ञकाः भवन्ति एतेषां सर्वेषामपि प्रत्ययानां प्रयोगः कर्मणि भावे क्रियते इति इदानीं च यथा च प्रशान्तमहिलामहोदयैरप्युक्तं यत् छात्रेषु सन्देहः जायते यत् तव्यत्तव्ययोरेतयोर्द्वयोरपि प्रत्ययो तव्यमात्रस्यैव शेषः भवति तदा एकेन केनापि अन्यतरेण प्रत्ययेन कार्यं कथञ्च प्रत्ययद्वयं विधीयते इति तत्र छात्रेभ्यः अहम् इदानीं वच्मि श्रूयताम् तव्यति तकारः अनुबन्धः अस्ति अतः अनुबन्धस्य तकारस्य प्रयोजनम् अस्ति प्रथमं प्रयोजनम् अस्ति तकारः इत्संज्ञकः अस्ति तेन तिक् इति उच्यते एकं सूत्रं वर्तते तित्स्वरितमिति अतः तव्यतेन सानुबन्धेन यदि वाक्यं निर्मीयते तदा तत्र स्वरित्स्वरः भविष्यति स्वरस्य व्याकरणे महत्त्वं वर्तते अतएव वैदिकमन्त्रस्योच्चारणकाले यदि स्वरस्य वैगुण्यं स्यात् तदा अर्थभेदः भवितुम् अर्हति उक्तञ्च स्वरतो वर्णतो वा मिथ्या प्रयुक्तो नतमर्थमाः स वाग्भद्रो यजमानं हिनस्ति इति अतः यदि स्वरित्स्वरा भवति मन्त्रेषु तदा ये अस्माकं मृत्युजा भवन्ति ते स्वकीयं हस्तं कर्णप्रदेशं नयन्ति इति स्वरितकरणमूलीयः इति याज्ञवल्क्यस्मृतिर्वदति अतः सानुबन्धकेन तव्यता अन्यः स्वरः भवति निरनुबन्धकेन तव्यप्रत्ययेन च आदिस्वरः भवति इति स्वरे भेदः प्रथमम् आसीत् अतः तव्यप्रत्ययः यदि क्रियते तदा तत्र आद्युदात्तः भवति एवं तव्यप्रत्ययः क्रियते चेत् तदा तत्र अनुदात्तस्वरं स्वरित्वम् इति सूत्रेण स्वरित्स्वरः भवति इति स्वरभेदः वर्तते अतः सिद्धान्तकौमुद्याः मूले लिखितम् अस्ति स्वरे भेदः इति इदानीं च पुनः चर्चा क्रियते यत् द्वितीयं केलिमर् प्रत्ययः अस्ति यद्यपि भगवतः पाणिने एतत् सूत्रं नास्ति एतच्च वार्तिकं वर्तते परञ्च एतदपि अस्माभिः ध्यातव्यं यत् वार्तिकेनापि महान् उपकारः कृतः यद्यत् पदं कदाचित् पाणिनिसूत्रेण निष्पन्नं न जायते इति अनुमीयते तेषां पदानां सिद्ध्यर्थं वार्तिककारेण यद् वार्तिकं निर्मितं तदपि पाणिनिशास्त्रे शास्त्रस्य उपकारकमेव अस्ति अतएव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयमिति उच्यते
अस्माकं एते त्रयः आचार्याः पूज्याः सन्ति इति कथा अन्या वर्तते यद्यथोत्तरं मुनीनां प्रामाण्यं परञ्च कात्यायनस्य महत्त्वं व्याकरणे पाणिने पाणिनेन अपेक्षया न्यूनं नास्ति इति अतः हेलिमरप्रत्यये तत्र रेफा इत्सञ्ज्ञकः अस्ति रेफा इत्सञ्ज्ञकः अस्ति तथा उपोत्तमं रीति इति सूत्रेण ऋत्स्वरः अन्यः भवति किञ्च ककारस्य अनुबन्धत्वात् कृत्वाच्च धातु गुणो न भवति धातु वृद्धिर्न भवति यतो हि किगिच्च इति सूत्रेण गुणवृद्धि तत्र निषेध्यते इति अतः एकस्यापि कस्यचिदपि अनुबन्धस्य महत्त्वं वर्तते भगवता पतञ्जलिना पाणिनेः आचार्यस्य महत्त्वं ख्यापयिता इको यणचिति सूत्रे उक्तं वर्णे नाप्यनर्थके न भवितव्यं किं पुनरीयता सूत्रेणेति अर्थात् भगवतः पाणिनेः एकः अपि वर्णः अनर्थकः नास्ति इति कस्यचिद् वर्णस्य प्रयोजनं दृश्यते साक्षात् कस्यचिद् वर्णस्य प्रयोजनम् अनुमीयते अत एव केचित् शुद्धादिष्टार्थवत् केचित् दृष्टादिष्टार्थवत् न सर्वथा अनर्थकम् इति पाणिनि एकमपि तत्र अक्षरम् अनर्थकं नास्ति इति पुनः चर्चा क्रियते तव्यत् प्रत्यये ककारः अनुबन्धकः अनुबन्धः नास्ति तत्र तव्यप्रत्ययेऽपि ककारः अनुबन्धः नास्ति अतः अत्र गुणस्य निषेधो न भवति अत एव यदि तव्यत् प्रत्ययः क्रियते तदा गुणश्च प्रसङ्गः यदि भवच्चेत् तदा सार्वधातुकार्धातुकयोः अथवा पुगन्तलघूपधस्य च इति सूत्रेण गुणो विधीयते इति परञ्च यदि केलिमर् प्रत्ययः क्रियते चेत् तदा ततः गुणनिषिध्यते इति अत एव भिदेलिमा इति भिद्धातुर्भिदिर्विदारणे धातो यदा केलिमर् प्रत्ययः क्रियते तदा एलिम् इति अवशिष्यते ककारस्य इत्सङ्गत तत्र प्राप्तस्य लघुपदगुणस्य निषेधः भवति अतः भिदेलिमा पचेलिमा इति रूपं जायते इति पुनश्च चर्चा भवति यत् एतेषु त्रिषु अपि प्रत्ययेषु यकार एव शिष्यते अतः केनापि एकेन अन्यतमेन प्रत्ययेन कार्यम् अथञ्च तत्र प्रत्ययत्रयं तत्र विहितं वर्तते तत्रापि शृण्वन्तु भवन्तः यद्यपि आचार्या अस्माकं जानन्त्येव परञ्च केचन छात्राः अपि गवेषिकाः उपस्थिताः सन्ति तान् अहं वच्मि यत् यत् प्रत्यये अनुबन्धः तकारः अस्ति अतः तित्स्वरितं तत्रापि गच्छति अत्र कित्सङ्ख्यकः प्रत्ययः नास्ति तेन गुणो न निषिध्यते तत्रापि गुणः भवत्येव यथा ची धातुः वर्तते तस्मात् धातोर्यदि यत् प्रत्ययः क्रियते चेत् तदा सार्वधात्वार्धात्वयोः इति सूत्रेण गुणः भवति तेन चेयम् इति रूपं जाति इदानीं जिज्ञासा भवति यत् क्व यत् प्रत्ययः कर्तव्यः क्व वा तव्यत् प्रत्ययः कर्तव्यः क्व क्यत् प्रत्ययः क्यत् प्रत्ययः कर्तव्यः क्व वा यत् प्रत्ययः कर्तव्यः इति तदा यथा च भवद्भिर्ज्ञायते एव यत् उत्सर्गापवादन्यायी व्याकरणी भवति प्रथमम् उत्सर्गशास्त्रं भवति अनन्तरञ्च तत्र अपवादशास्त्रं भवति तथैव तव्य अनियत् केलिमर् एते चत्वारः प्रत्ययाः सामान्यप्रत्ययाः सन्ति एतेषां प्रत्ययानां प्रयोगस्तु सर्वेभ्यः धातुभ्यः सर्वविधधातुभ्यः कर्तुं शक्यते इति परञ्च यत् प्रत्ययः सर्वेभ्यः धातुभ्यो न भवति तथैव सूत्रमस्ति अचो यत् अजन्तात् धातोरेव यत् प्रत्ययो भवति अतः यद्यत् अजन्त यः अजन्तधातुर्भवति तस्मादेव धातुः अस्माभिः यत् प्रत्ययः प्रीयते उदाहरणे मया चेयमिति दत्तं ची धातुः अजन्तो वर्तते अत एव तत्र यत् प्रत्ययः अस्माभिर्विहितः देयमिति दाधातु अजन्तः वर्तते अत एव यत् प्रत्ययः क्रियते इत्यन्या कथा वर्तते यत् यत् प्रत्यये परे आकारं तस्य धातोराकारसेत्वं विधीयते इत्यति इति सूत्रे इति कथा त्वन्या भवति परञ्च दा इति आकारन्तः धातु ग्ला इति आकारन्तः धातु म्ला इत्याकारन्तः धातुः वर्तते अत एव एतेभ्यः धातुभ्यः यत् प्रत्ययः कर्तुं शक्यते इति अचो यत् इत्यपि सामान्यसूत्रं वर्तते एतदपि ध्यातव्यम्
कदाचित हलंत धातुभ्य अपि यत् प्रत्ययः भवति परंच सर्वेभ्य हलंत धातुभ्य यत् प्रत्ययः कर्तुं न शक्यते यतो हिरि हलोर यति इति सूत्रं वर्तते तत् सूत्रं ब्रूते ऋकारान्तो यो धातु हलन्तश्च यः धातु तेभ्य धातुभ्य अण्यक्तव्य अतः केचन विशिष्टा एव हलन्त धातवा भवन्ति तेभ्य अस्माभिः यत् प्रत्ययः कर्तुं शक्यते सर्वेभ्य हलन्त प्रत्ययेभ्य कर्तुं न शक्यते अतः रिहलोर्ण्यत् इति ण्यत् प्रत्ययस्य यत् सामान्य सूत्रं वर्तते तदपि सूत्रं प्रवाद्य शतिशहोश्च इति सूत्रेण शक धातो सह धातोश्च तत्र यत् प्रत्ययः विधीयते यतो हि शक्लिरि धातु वर्तते तत्र तत् शत इति वर्तते तत्र ककारान्तः धातु हलन्तः वर्तते अतः हलन्तत्वात् रिहलोर्ण्यत् इति सूत्रेण ण्यता भाव्यमासीत् परञ्च विशेषेण सूत्रेण तत्र सकिसहोश्च इति सूत्रेण ण्यत् प्रत्ययः बाध्यते यत् प्रत्ययः विधीयते तेन सह्यम् इति शक्यमिति प्रयोगः कर्तुं शक्यते एवमेव केचन अन्येऽपि हलन्तधातवः अभवन् यथा गद् मद् चर्यमश्चानुपसर्गे गद् मद् चर्यम् एते धातवः यदि स्युः तदा तत्र यदि सोपसर्गः नास्ति चेत् उपसर्गरहितश्चेत् तदा तत्र यत् प्रत्ययः कर्तुं शक्यते गद्यं मद्यं चर्यम् इति न्यम् न यदि नि उपसर्गः क्रियते चेत् तदा तत्र ण्यदेव स्यात् न्याम्य इति प्रयोगः भवति अतः सिद्धान्तकौमुद्या मूले लिखितमस्ति उपसर्गरहितस्य अनुपसर्गे इति उपसर्गे इति किं नियाम्यः यदि सोपसर्गसहिता यव धातु स्यात् तत्र तु ण्यत् प्रत्ययः एव भवितुम् अर्हति इति पुनश्च इदानीं चर्चा भवति यत् प्रत्ययः अस्ति अत्र परञ्च केचन अजन्तधातुरपि केचन धातवः अपि सन्ति तेषां तु क्यप् प्रत्ययः भवति तदा तत्र विशेषरूपेण धातुः तत्र उल्लेखः क्रियते लक्षणप्रतिपदोक्तयो प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषा वर्तते यच्च सामान्येन लक्षणेन किमपि उच्यते तत्र यदि प्रतिपदोक्तेन पदम् उच्चार्य किमपि विधीयते चेत् तदा तस्य वैशिष्ट्यं भवति तेन पदोच्चरितेन लक्षणेन सामान्यलक्षणं बाध्यते इति अतः एतिस्तु शास् ब्री द्रीजु शक्य अत्र धातूनां नाम ग्रहणं कृत्वा उल्लेखः कृतः अस्ति अतः अजन्तो वा धातु स्यात् हलन्तो वा धातु स्यात् यदि एते धातवस्तु तथा एतेभ्यः धातुभ्यस्तु क्यप् प्रत्ययः एव भवितुम् अर्हति अतः स्तु धातुः वर्तते तत्र यदि क्यप् प्रत्ययः क्रियते तदा स्तुत्यः इति भवति भवन्तः पश्यन्तु यदि क्यप् प्रत्यये पकारः अनुबन्धः न कृतः स्यात् तदा अत्र तुगागमः भवितुं नार्हति यतो हि ह्रस्वस्य पितृकृति तु केवलस्य कृत् प्रत्ययस्य केवलेन कृत् प्रत्ययसम्मुखे उत्पदे वा तत्र तु भवितुं नार्हति एतादृशः कृत् प्रत्ययः स्यात् यः ककारे संज्ञकः स्यात् अतः यः प्रत्यये ककारः अनुबन्धः वर्तते अतः ह्रस्वान्तो यो धातुः भवति तस्मात् तत्र तुक् आगमो भवति तेन स्तुत्यः इति भवति एवं च अनेकानि उदाहरणानि तत्रैव वर्तन्ते स्तुत्यः तत् इत्यः इडगतौ धातुः वर्तते अयमपि अजन्तः धातुः वर्तते अजन्तत्वात् अत्र यत् प्रत्ययः प्राप्नोति स्तु धातुरपि अजन्तः वर्तते अजन्तत्वात् अचो यत् इति सूत्रेण यत् प्राप्नोति परञ्च अस्मिन् सूत्रे प्रतिपदोक्तम् उच्चरितम् अस्ति अतः प्रतिपदोक्तत्वात् एतेभ्यः धातुभ्यः क्यप् प्रत्यय एव भविष्यति क्यप यद् बाध्यते इति शासु अनुशिष्टौ धातुः भवति तस्मात् यदा क्यप् प्रत्यय क्रियते तदा अत्र शास् इदं हलो इति सूत्रेण शासः
यः आकारः वर्तते तस्य इकारः आदेशः भवति सासि वसि घसीदां च इति सूत्रेण सकारस्य मूर्धन्यादेशः भवति तेन शिष्य इति रूपं भवति इति रूपसिद्धिप्रकारः छात्रज्ञायते एव एवं च ब्रिङ् सम्भक्तौ धातुः वर्तते अजन्तो धातुः वर्तते अजन्तत्वादस्मात् धातु यत् प्रत्ययस्य प्राप्तिः अस्ति परञ्च त्यपा यत् प्रत्ययः बाध्यते केवलं ब्री धातु रिदन्तः आसीत् अतः रिदन्तत्वात् रि हलो ण्यप् इति सूत्रेण ण्यपावादः स्यात् परञ्च अत्र प्रतिपदोक्तोच्चरितत्वात् तत्र त्यप् एव भवति तेन वृत्त्यः इति रूपं जायते आदित्यः आदित्यो गुरुः इति उपसर्गेण धात्वर्थो बलादन्यत्र नीयते प्रहार आहार विहार संहार परिहार वदिति यद्यपि दृङ् धातुः अस्ति अत्र दिङ् धातुः अस्ति विदारणे अर्थे विभक्ते अर्थे आसीत् परञ्च आ उपसर्गवशात् तत्र आदरकरणम् इत्यर्थः जायते आदृत्यो गुरुः आदृत्या माता आदृत्यं मित्रमिति कर्मणि प्रयोगः भवति अतः कर्मणः उक्तत्वात् कर्मणः अनुसारम् एव तत्र इदानीं लिङ्गस्य प्रयोगः क्रियते इति आदित्यः इति प्रयोगः भवति परञ्च तत्रैव पुनः क्यप् प्रत्ययविषये चर्चा अस्ति कदाचित् क्यप् प्रत्ययः कदाचित् यत् प्रत्ययः एकत्रापि भवितुम् अर्हति पदः सुपि क्यप् च यदि सुप्युपपदे पदे क्यप् च यत् अर्थात् यदि सुबन्तं पदम् उपपदे तिष्ठति चेत् तदा वद् धातु क्यप् प्रत्ययः अपि कर्तुं शक्यते यत् प्रत्ययोऽपि कर्तुं शक्यते भवन्तः अत्रैव पश्यन्तु यत् उभयोः प्रत्ययोर्कीदृशः भेदः जायते यदा क्यप् प्रत्ययः क्रियते चेत् वद् धातु तदा तत्र सम्प्रसारणं भविष्यति तकारस्य इत्संज्ञकत्वात् तेन ब्रह्म शब्दाद् यदि क्रियते तदा ब्रह्मोद्यम् इति भविष्यति ब्रह्म नाम वेदः त ब्रह्म वदति इति ब्रह्मोद्यम् अत्र ब्रह्म शब्द कर्म उपपदे अत्र वद् धातु क्यप् प्रत्ययः क्रियते चेत् तदा तत्र सम्प्रसारणं जायते तेन ब्रह्मोद्यम् इति भवति यदि क्यप् प्रत्ययः न क्रियते यत् प्रत्ययः क्रियते चेत् तदा ब्रह्म वद्यमिति भवति अतः द्वयोर्भेदः अस्ति अतः छात्रे एवं न जिज्ञासितव्यं यत् क्यप् प्रत्ययेऽपि यकारः शिष्यते यत् प्रत्ययेऽपि यकारः शिष्यते ण्यप् प्रत्ययेऽपि यकारः शिष्यते तदा केनापि अन्यतमेन प्रत्ययेन सर्वं कार्यं शिष्यति इति त्रयाणामपि भेदः वर्तते इति एवं च अग्रे चलामः यदा ण्यक् प्रत्ययस्य विषये चर्चा क्रियते चेत् तदा सामान्यं सूत्रम् अस्ति रिहलो ण्यक् अतः रिदन्तः यः धातुः भवति सामान्यतया तस्तेभ्यः धातुभ्यः ण्यक् प्रत्ययो भवति ण्यक् प्रत्यये णकारः अनुबन्धः अस्ति अतः णकारस्य अनुबन्धकत्वात् ऋत्वा च अतः गुणवृद्ध्यो तत्र बाधा आसीत् ऋक् प्रत्यये णकारः अनुबन्धः अस्ति ऋत्वा च अचोणिति इति सूत्रेण वृद्धिः स्यात् अथवा अत् उपधाया इति सूत्रेण वृद्धिः स्यात् इति अजन्तः यदि धातुः स्यात् यथा क्रीधातुः वर्तते तस्मात् ऋणक् प्रत्ययः क्रियते चेत् तदा कार्यं धार्यमिति प्रयोगः न चौरहार्यं न च भाज्यमिति प्रयोगः तत्र हार्जमिति ह्रीधातुर्ण्यत् भाज्यम् अत्र तत्र भजधातुर्ण्यत् क्रियते यतो हलन्तः धातुः वर्तते यदि भजधातुः हलन्तः अस्ति चेत् तदा अचोणिति सूत्रेण वृद्धेः प्रसङ्गः नास्ति अत एव तत्र अतोपधाया इति सूत्रेण वृद्धिर्भवति अत एव पाठ्यं लेख्यम् इत्यादि स्वस्थलेषु यदा गुणवृद्धेः प्रसङ्गः स्यात् तदा ण्यत् प्रत्यये यत्र गुणस्य प्राप्तिः तत्र गुणस्य यत्र गुणवृद्धेः प्राप्तिः तत्र वृद्धिः स्यात् परञ्च यत्र गुणवृद्ध्यो उभयोरपि प्राप्तिः स्यात् तदा गुणापवादो वृद्धिः तत्र वृद्धिरेव भवति गुणो न भवति इति इत्थञ्च कृत्यप्रत्ययानाम् एतेषाम् उल्लेखः सामान्यतया कृदन्तप्रत्ययस्य प्रारम्भे कृतः आसीत् यद्यपि मया उक्तं यत् तत्र भावकर्मणो इत्यनेन केचन प्रत्ययाः भावे केचन कर्मणि अन्ये च कर्तरिप्रयोगाः भवन्ति इति तत्र इदानीं विचारः क्रियते यदि भावे प्रत्ययः क्रियते चेत् तदा किल्लिङ्गमिति तदा तत्रैव लिखितम् अस्ति
भावे औत्सर्गिकम एकवचनम, औत्सर्गिकम एकवचनम क्रियते क्लीवत्वञ्च। अतः यदा प्रत्येन भावः अर्थात् क्रिया अविहितः स्यात् तदा तत्र सामान्यतया नपुंसकलिङ्गस्य प्रयोगः क्रियते, एकवचनस्य प्रयोगः क्रियते इति सामान्ये नपुंसकमिति प्रयोगः इति भवत्येव। परञ्च इदानीं चर्चा क्रियते यत् कर्तरि अर्थे के के प्रत्ययाः सन्ति। तत्र प्रथमं सूत्रमस्ति णवुल् त्रिचौ इति। परञ्च णवुल् त्रिचौ इत्यस्य चर्चा इदानीम् अस्माभिः न करिष्यते। णवुल् त्रिचौ इत्यस्य प्रयोगस्तु तत्र शब्दरूपसाधनाय, परञ्च वाक्यप्रयोगे येषां प्रत्ययानां प्रयोगः आवश्यकः अस्ति प्रथमतया तेषामेव चर्चा मया करिष्यते। यथा च मया उक्तं लोट् लकारस्य स्थाने विधि लिङ्ग् लकारस्य स्थाने अस्माभिः कृत्यप्रत्ययानां प्रयोगः कर्तुं शक्यते, तथैव लट् लकारस्य स्थानेपि केचन प्रत्ययाः अस्माभिः प्रयोक्तव्या। यदि कदाचित् कस्यचित् धातो लट् रूपं न जानाति कश्चित् छात्रा, तदा तेषां पार्श्वे अन्योप्युपायः अस्ति, स च उपायः अस्ति शत्रिप्रत्ययस्य, स च उपायः अस्ति शानच प्रत्ययस्य। अतः लट् लकारेण यः अर्थः अस्माभिर्ज्ञायते स एव अर्थः शत्रिप्रत्ययेन शानच प्रत्ययेन ज्ञातुं शक्यते इति। यतो हि पाणिने सूत्रम् अस्ति लटशत्रिशानचावप्रथमासमानाधिकरणे, लटस्थाने एतौ द्वौ प्रत्ययो भवतः, पुनः जिज्ञासते तत्शत्रिप्रत्ययः स्यात् क्ववासानच प्रत्ययः स्यात्। तदा उच्यते यः सकर्म यत् यत् परस्मैपदीया धातु तस्मात् शत्रिप्रत्ययः, यश्चात्मने पदे धातु तस्मात् शानच प्रत्ययः, यश्चोभयपदी धातु तस्मात् उभावपि प्रत्ययो भवतः एव। अतः कदाचित् क्रियायाः स्थाने अपि प्रयोगः क्रियते, यथा बालकः पठति इत्यस्य स्थाने बालकः पठन् अस्ति, बालकः पठन् अस्ति। यद्यपि अस्ति क्रियायाः प्रयोगः सर्वत्र भवति, नागेशभट्टेन तत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यत्र उक्तं यत् अस्तितः अस्ति क्रियायाः सर्वत्र प्रयोगः भवति, घटः अस्ति पटः अस्ति, अतः सामान्यतया अस्ति क्रियायाः प्रयोगः कर्तुं शक्यते बालकः पठन् अस्ति। अत्र पठति इत्यस्य यः अर्थः पठनक्रिया ज्ञातुं शक्यते इति। यदि धातुः आत्मनेपदे अस्ति चेत् तदा तस्मात् शत्रुप्रत्ययः कर्तुं न शक्यते, तस्मात् सानत्प्रत्ययः कर्तुं शक्यते। इदानीं सङ्गोष्ठ्यां छात्राः वर्धमानाः दृश्यन्ते, अत्र वृद्धिवर्धने धातुः आत्मनेपदी वर्तते तस्मात् धातुः शानच् प्रत्ययः क्रियते इति। अतः वृद्धि शानच् यदा क्रियते तदा पुनश्च कर्तरि शप् इति सूत्रेण शप् भवति सार्वधातुकत्वात्, तत्र गुणो भवति, एवं च आने मुक् इति सूत्रेण मुमागमो भवति तेन वर्धमानः एधमानः। यदि उभयपदी धातुः अस्ति चेत् तदा तत्र शत्रुशानच् उभौ कर्तुं शक्यते, याचन् याचमानः, पचन् पचमानः। कदाचित् च विशेषणरूपेणापि शत्रुप्रत्ययस्य प्रयोगः शानच् प्रत्ययस्य प्रयोगः कर्तुं शक्यते इति। क्व इति? तदा उच्यते प्रथमान्तभिन्नं यदि पदं स्यात् समानाधिकरणरूपेण तदा एव प्रयोगः भवितुम् अर्हति। लटशत्रिशानचाव अप्रथमासमानाधिकरणे, प्रथमासमानाधिकरण्यं न स्यात् तदा एव कर्तुं शक्यते इति अभिप्रायः। यथा च पचमानं बालकं पश्य, अत्र बालकम् इति कर्म वर्तते, द्वितीया विभक्ति अस्ति, प्रथमा नास्ति, तत्समानाधिकरणम् अस्ति, अत एव तत्र पचमानं बालकं पश्य इति। पचन्तं वा बालकं पश्य इति प्रयोगः, परञ्च वदति
ऐभो एवं न वक्तव्यम्। यतो हि अस्मिन् सूत्रे लटः इति प्रयोगः आवश्यकः नास्ति। यतो हि इतः प्राग् वर्तमाने लट् इति एकं सूत्रमस्ति, तस्मात् सूत्रात् लट् इत्यस्य अनुवृत्तिः सूत्राणां स्यात्। अस्मिन् सूत्रे लट् इत्यस्य प्रयोगः आवश्यकः नास्ति, तथापि भगवता पाणिना लट् इति उच्चारणं कृतम्। एतेन ज्ञायते क्वचित् प्रथमासमानाधिकरणेऽपि भवत्येव। सिद्धान्तकौमुद्याः मूले लिखितमस्ति, वर्तमाने लट् इत्यतः लट् इत्यनुवर्तसामर्थे पुनः अत्र लट् ग्रहणेन क्वचित् प्रथमासमानाधिकरणेऽपि। अध्यापकस्सन् ब्रवीम्, ब्राह्मणस्सन् ब्रवीम्, गुरुस्सन् ब्रूते, एतादृशेषु स्थलेषु अप्रथमासमानाधिकरणेऽपि तत्र शत्प्रत्ययस्य प्रयोगः दृश्यते इति। शत्प्रत्ययस्य प्रयोगः शास्त्रे कथं भवति एतस्य प्रशान्तमेला महोदयेन दृष्टान्तं किमपि उपस्थापितम् आसम्। श्रावं श्रावं मे मनः तत्र मुदितं। गीतायाः अपि एकम् इदानीम् एकं श्लोकं श्रावयां यत् शक्तिप्रत्ययस्य उदाहरणम् अस्ति। तत्र अस्ति, पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निविशन्नपि। भवन्तः पश्यन्तु, यदि शत्रुप्रत्ययस्य ज्ञानं छात्रेभ्यः नास्ति चेत् तदा गीतायाः अस्य श्लोकस्य अर्थस्तेन कथं ज्ञातुं शक्येत। एकस्मिन्नेव श्लोके मध्ये तत्र दश धातुभ्यः शत्रुप्रत्ययस्य प्रयोगः कृतः अस्ति। अतः यथा तिङन्तप्रयोगस्य आवश्यकता भवति, तथैव कृदन्तस्यापि आवश्यकता भवत्येव। इत्थञ्च अस्माभिर्ज्ञायितं यत् लटः स्थाने शत्रुप्रत्ययः सनच् प्रत्ययः कर्तुं शक्यते इति। न केवलं लटस्थाने एव, लटस्थाने अपि। अत एव तत्र अन्यत् सूत्रम् अस्ति, लटः सद्वा। यथा लटस्थाने शत्रुप्रत्ययः क्रियते सनच् प्रत्ययः क्रियते, तथैव लटस्थाने अपि कर्तुं शक्यते इति। सत्सञ्ज्ञकौ एतौ प्रत्ययौ, तौ सत् इति सूत्रं वर्तते। अतः तौ सत् इति सूत्रेण सत्र सानचोः एतयोर्द्वयोः सत्संज्ञा भवति। यथा लटस्थाने प्रयोगः क्रियते, तथैव लटस्थाने अपि एतौ द्वौ प्रत्ययो विधीयेते इति अर्थः। पुनः कश्चित् छात्रः जिज्ञासते, अयि भो, अस्माभिः कथं ज्ञायते यत् अयं शत्रुप्रत्ययः लटस्थानिकः लृढस्थानिको वा, अयं शत्रुप्रत्ययः लट सानच् प्रत्ययः लटस्थानिकः लृढस्थानिको वा। तदा तत्र समाधानं दीयते, यथा च धातुरूपेष्वपि विकरणेन प्रत्ययेन अस्माभिर्ज्ञायते यद् भवतीति लट् लकारस्य, भविष्यतीति लट् लकारस्य, तथैव विकरणे कुर्वन् इति लटस्थाने, करिष्यन् इति लटस्थानिकः, एवम् एव कुर्वाणः इति लटस्थानिकस्यानत्, करिष्यमाणः इति लटस्थानिकः। अतः विकरणेन प्रत्यान्तरेण च अस्माभिर्ज्ञायते यत् अयं सत्यप्रत्यय लटस्थानिको वा लटस्थानिको वा इति। इदानीं चर्चा भवति, कालस्तु त्रिविधः भवति, वर्तमानकालस्य स्थाने शत्रुसत्ययो प्रत्ययो भवतः, भूतकालेऽपि भविष्यत्कालेऽपि शत्रुसत्प्रसानचो भवतः। परञ्च भूतकालस्य स्थाने कश्चित् प्रत्ययः भवति न वा इति। तदा तत्र समाधानं दीयते, भूते। भूते इति अधिकारसूत्रं वर्तते, भूतकालेऽपि केचन कृतप्रत्ययः कृदन्तप्रत्ययः विधीयन्ते, यथा तत्तवतु। एतौ प्रत्ययौ निष्ठासंज्ञकौ भवतः, तत्तवतु निष्ठा। अतः भूतकालिकः यदि कश्चन प्रयोगः स्यात्, यथा लङ्लकारस्य रूपं छात्रेण न ज्ञायते, लुङ् लकारस्य प्रयोगः छात्रेण न ज्ञायते, लृटः प्रयोगः यदि कदाचित् कर्तुं न शक्यते, भूतस्तु एक एव भयावहः भवति, अत्र तु भूतः अपि त्रिधा वर्तते, तत्र परोक्षभूतः, आसामान्यभूतः,
अनद्यतन भूतश्च। अतः अनद्यतन भूते यथा च लंग लकारस्य प्रयोग क्रियते तस्य तत्स्य स्थाने अप्तक वक्तो एतयोः द्वयोः प्रत्यय प्रयोग कर्तुं शक्यते। किंच परोक्ष भूते स्थले भी कर्तुं शक्यते यतो हि तत्र तथा उल्लेखा नास्ति भूते इति सामान्यतया दत्तमस्ति। अतः लंग स्थाने भी प्रयोक्तुं शक्यते लिट स्थाने अपि सत्रसान चो एतो प्रत्यय कर्तुं शक्यते इति। परंतु एतद्ध्यातव्यम् तव तु प्रत्ययस्य प्रयोगस्तु सर्वदा कर्तरि अर्थे एव भवति अतः कर्तुः तत्र उक्तता भवति कर्मणः अनुक्तता भवति। अतेव रामः वनं गतवान् सीता वनं गतवती मित्रं वनं गतवती इति प्रयोगः भवति। परञ्च यदि एकता प्रत्यय क्रियते चेत् तदा एकता प्रत्ययस्य सामान्यतया कर्मणि भावे प्रयोगः भवति सामान्यतया उच्यते। परंच केचन एतादृशाः अपि धातवः सन्ति येभ्यः धातुभ्यः अर्थ प्रत्ययः अपि कर्तरि अर्थे भवति गत्यर्था कर्मक श्लेष सिंह स्थास वस जन रुह जीव जतिभ्यश्च इति सूत्रं वर्तते। गत्यर्थकाः ये धातवः सन्ति तेभ्यस्तु उक्तः प्रत्ययः कर्तरि कर्मणि भावे त्रिषु अपि स्थलेषु कर्तुं शक्यते। बालकः ग्रामं गतः बालिका ग्रामं गता मित्रं ग्रामं गतमिति। अब बालकेन गतम भाववाच्य प्रयोग कर्तुं शक्यते इति। अब बालकेन ग्रामः गतः कर्मणि प्रयोग कर्तुं शक्यते इति। स स्थितः तेन स्थितम् इति कर्तुं शक्यते यतो हि अकर्मको धातु वर्तते कर्मणि प्रत्यय कर्तुं न शक्यते इति। अतः कर्तरि भावे कर्तुं शक्यते अकर्मकेभ्यः धातुभ्यः इति। अतः गत्यर्थक अकर्मक सिंह श्लेष स्था वस जन रुह जिद एते ये धातुवः भवन्ति एतेभ्यः धातुभ्यः कर्तरि अपि यक्तः प्रत्ययः कर्तुं शक्यते कर्मणि अपि कर्तुं शक्यते भावे अपि कर्तुं शक्यते। यदि अकर्तम तत्र अकर्मकः धातुः स्यात् तदा कर्मणि कर्तुं न शक्यते केवलं कर्तरि भावे एव कर्तुं शक्यते इति। अन्ये ये धातवः सन्ति प्रायः तेभ्यः धातुभ्यः तत्र कर्मणि भावे एव प्रत्ययः भवति इति। अतः तत्र प्रत्ययस्य प्रयोगः भूतकाले कर्तुं शक्यते कर्मणि कर्मवाच्ये भावे भाववाच्ये कदाचित् च कर्तृवाच्येऽपि प्रयोगः कर्तुं शक्यते इति अस्य आशयः। परञ्च तव तु प्रत्ययस्य प्रयोगस्तु सर्वदा कर्तरि अर्थे एव कर्तुं शक्यते कर्मणि भावे कदापि कर्तुं न शक्यते इति। इदानीं प्रश्ने जिज्ञासते अयि भो भवद्भिरुक्तं यत् कर्म तत्र उक्तं भवति तदा कर्ता अनुक्तं भवति तदा किं तव्य तव्य अनियर् प्रत्ययकरणे कर्तरि केवलं तृतीया स्यात्? मास्तु, तथा नास्ति। षष्ठी अपि कर्तुं शक्यते यतो हि सूत्रम् अस्ति कृत्यानां कर्तरि वा। यदि कृत्य प्रत्ययानां प्रयोगः क्रियते चेत् यदि कृत्य प्रत्ययानां प्रयोगः कर्तुं क्रियते चेत् तदा कर्तरि षष्ठी विभक्तिः अपि भवति। त्वया मया सेव्यो हरि अतव मम सेव्यो हरि अतेव संस्कृत भारत्या लोकहितं मम करणीयम् इति प्रयोगः। लोकहितं मया करणीयम् इत्यपि प्रयोगः। अलोकहितं मम करणीयम् इत्यपि प्रयोगः। तत्रैव मनसा सततं स्मरणीयं तत्र मनसा इति तृतीया अस्ति वचसा इति तृतीया वचसा सततं वदनीयं तृतीया अस्ति। अतः तत्र सूत्रमस्ति यत् षष्ठी प्रत्यापि कृतप्रत्ययानां प्रयोग योगे कर्तुं शक्यते एवमेव तस्य च वर्तमाने इति कारके प्रयोगः अस्ति। यदि तत्र वर्तमाने अर्थे कश्चन प्रत्ययः भवति चेत् तदा तेषां योगे षष्ठी अपि कर्तुं शक्यते राज्ञा मतः बुद्धः पूजितो वा। अतः कदाचित् कर्तरि तृतीया अपि भवति कदाचित् कर्तरि षष्ठी प्रयोगोऽपि भवति इति सामान्यतया। इदानीं पुनः चर्चा क्रियते अयि भो लिट् लकारस्य स्थाने कश्चन विशेषकृत् प्रत्ययः अस्ति वा? तदा तत्रापि समाधानम् अस्ति लिटः कानज् वा क्वसुश्च। लिट् लकारस्य स्थानेऽपि
कानच प्रत्यस्य प्रयोग क्रियते, वसु प्रत्यस्य प्रयोग क्रियते। यद्यपि केचन आचार्यः वदन्ति यत् एतौ प्रत्ययौ छन्दसि एव प्रयुज्यन्ते, परन्तु तथा मास्तु। लोके एतौ प्रत्ययौ कानच वसु प्रत्ययाः प्रयुज्यन्ते एव। निषेधु सीमासन बंध धीरा, तत्र रघुवंशस्य श्लोक अस्ति, स्थितस्थिता मुच्चलितः प्रयाताम् निषेधु सीमासन बंध धीरा, जलाभिलाषी जलमाददानाम् छायैव ताम्बूपतिरन्वगच्छत्। अत्र निषेधुषी, अत्र कसु प्रत्यस्य प्रयोग लोकेऽपि दृश्यते इति। अयोध्या राज्यं चक्राणो रामः, अयोध्या राज्यं चक्राणो रामः, अत्र चक्राण इति प्रयोग क्रियते। एवमेव वनं जग्मिमान् रामः, वनं जगन्वान् रामः, एतेषु प्रत्ययेषु विकल्पेन इति प्रत्ययः भवति, अतः क्वसो ऋट् विकल्पेन भवति चेत् तदा जग्मिमान् रामः जगन्वान् रामः इति प्रयोग। अतः यथा वेदे छन्दसि लिटस्थाने कानच कोसु एतयोः प्रत्ययोः प्रयोगः भवति, तथैव लोकेऽपि एतयोः प्रत्ययोः दृश्यते इति। पुनः अनुवादार्थं कदाचित् एवं भवति यत् एकेन कर्त्रा कार्यद्वयं विधीयते, तदा जिज्ञासा भवति कार्यद्वयं विधीयते चेत् तदा कः प्रत्ययः कर्तव्यः। तदा सूत्रमस्ति समानकर्तृकयो पूर्वकाले, समानकर्तृक समानः तुल्यः एकः कर्ता ययोः क्रिययोः, समानकर्तृक यदि एकस्याः क्रिया यदि अनेकस्याः क्रियायाः कर्ता एकः स्यात् तदा पूर्वकाले या कर्ता पूर्वकालिकी या क्रिया तद्बोधको यो धातुः तस्मात् धातोः त्वा प्रत्ययः विधीयते, भुक्त्वा व्रजति देवदत्तः। इदानीं देवदत्तः तेन क्रियाद्वयं विधीयते, भोजनक्रिया गमनक्रिया च। एतयोर्द्वयोरपि क्रियो भोजनक्रिया पूर्वकालिकी क्रिया वर्तते, अतः अत्र भुज धातुक्त्वा प्रत्ययः क्रियते, तेन भुक्त्वा व्रजति देवदत्ता इति। परञ्च एतद् ध्यातव्यं न केवलं क्रियाद्वयमिति, द्विवचनम् अतन्त्रम्, अतः एकाधिका द्व्याधिका क्रिया अपि कर्तुं शक्यते इति। देवदत्तः स्नात्वा भुक्त्वा पीत्वा वा गच्छति, अत्र एक एव कर्ता देवदत्तः अस्ति, स स्नाति, सः भुङ्क्ते, सः पिबति, सः व्रजति, अतः तत्र क्रियाचतुष्टयं विधीयते तेन एकेन कर्त्रा देवदत्तेन, तदा क्रिया भवति। ततः प्राक् सर्वा क्रिया पूर्वा क्रिया एव अस्ति, अतः अन्तिमां क्रियां विहाय पूर्ववर्तिन्यः यावत्यः क्रियाः वर्तन्ते तासु सर्वासु क्त्वा प्रत्ययः विधीयते इति। अतः देवदत्त स्नात्वा भुक्त्वा पीत्वा विद्यालयं व्रजति इति प्रयोगः दृश्यते इति। परञ्च कश्चित् जिज्ञासते कि मृत्वा इत्यस्य स्थाने अन्योऽपि प्रत्ययः कर्तुं शक्यते वा, सत्यम्, परञ्च ध्यातव्यं तदा एव त्वा इत्यस्य स्थाने अन्यः प्रत्ययः कर्तुं शक्यते यदा त्वा प्रत्यान्तस्य केनापि समासः स्यात्। अतेव अन्यत् सूत्रमस्तति समासे अने पूर्वे त्वो ल्यप्, यदि समासः अस्ति चेत् परञ्च ध्यातव्यम् अनयुक्ते न भिन्न व्यतिरिक्तः भवेत्, न समासः न स्यात्। यदि न भिन्नः कश्चित् समासः स्यात् तदा त्वा इत्यस्य स्थाने ल्यप् प्रत्ययस्य प्रयोगः क्रियते इति। न अनय इति एतदपि ध्यातव्यं, तन्न नय अनय अत्र नय पर्युदासे अर्थे अस्ति, पर्युदास सदृश ग्राही, अतः यथा नय इति अभ्यम् तथैव नय भिन्नम् अन्यत् किमपि पदं स्यात् अभ्यम्। तेन यदि समासः क्रियते चेत्
उगति प्रादेय इति सूत्रेण तदात्वात् इत्यस्य स्थाने लेप् प्रत्ययः कर्तुं शक्यते इति. यथा उपगम्य स गुरुम् उपगम्य अधीते अथवा स गुरुम् उपगत्य अधीते. अत्र अनुनासिकान्तो युधातु तत्र विकल्पेन अनुनासिकस्य लोपः भवति. ल्यपि च इति सूत्रेण विकल्पेन भवति. यथा च अनुदात्तोपदेशमनोत् तनोत्यादिनाम् अनुनासिकलोपो झलिति इत्यनेन तु अनुनासिकान्तेभ्यः धातुभ्यः नित्येन भवति अनुबन्धस्य अनुनासिकस्य लोपः हत्वा गत्वा भुक्त्वा वा. परञ्च यदि ल्यप् प्रत्ययः क्रियते चेत् तदा क्वचित् विकल्पे व्यवस्थित विभाषेयम्, क्वचित् नित्येन भवति अनुबन्धस्य अनुनासिकस्य लोपः, क्वचित् विकल्पेन भवति. अतः गमधातुभ्यः विकल्पेन अनुबन्धस्य अनुनासिकस्य लोपः भवति, तेन उपगम्य उपगत्य इति प्रयोगः कर्तुं शक्यते इति. अतः कदाचित् वाक्य सौन्दर्यलाभाय समासवाक्यस्य प्रयोगः क्रियते, क्वचित् अक्त्वा प्रत्ययस्य प्रयोगः क्रियते, क्वचित् ल्यप् प्रत्ययस्य प्रयोगः क्रियते, येन वाचि सौन्दर्यं स्यात्, वाक्ये सौन्दर्यं स्यात्. अतः आचार्येन अनेके प्रकल्पाः अस्माकं कृते प्रदत्ताः सन्ति, तिङन्तेन प्रयोगः कर्तव्य, कृदन्तेन वा प्रयोगः कर्तव्य इति. इदानीं यावत् कर्तृप्रत्यय विषये मया चर्चा न कृता इति प्रियव्रताः अस्मान् पश्यन्ति इति, अतः संक्षेपतया कर्तृप्रत्ययस्य मया उल्लेखः क्रियते इति. भवन्तः विचारयन्तु, ये भावप्रत्ययेपि केचन प्रत्ययाः सन्ति, यथा च ल्युट् प्रत्ययः अस्ति. ल्युट् प्रत्ययस्य प्रयोगः भावे अर्थे क्रियते. ल्युट् प्रत्ययः यदि क्रियते चेत् ल्युट् च इति सामान्येन, तदा ल्युडन्तस्य नपुंसक प्रयोगः भवति. अतः ल्युडन्तं क्रियाबोधकमेव. करणं त्रिधातो प्रयोगः स्यात्, करणं वा प्रयोगः स्यादिति. दा धातु प्रयोगः स्यात्, दानम् इति प्रयोगः स्यादिति. दानम् इति भावे अर्थे प्रयोगः अस्ति. अतः ल्युट् प्रत्ययस्य प्रयोगः भावे प्रयोगे क्रियते. कदाचित् अन्य अर्थेपि ल्युट् प्रयोगः भवति. अत एव अन्यदपि सूत्रम् अस्ति, करणाधिकरणयोश्च. करणे अर्थेपि अधिकरणे अर्थे अपि ल्युट् प्रयोगः क्रियते इति. परञ्च नपुंसके भावे एकता, यदि एकता प्रत्ययः भावे अर्थे क्रियते चेत् तदा तत्र नपुंसकस्यैव प्रयोगः भवति, हसितम् इति प्रयोगः भवति. एवमेव घञ् प्रत्ययस्य प्रयोगः भावे क्रियते, तत्रैव भावे इति सूत्रमस्ति. सिद्धावस्थापन्ने धातोर्घञ् स्यात्, यद्यपि क्रिया द्विधा भवति, साध्या क्रिया सिद्धा क्रिया च इति. भूषणसारादिग्रन्थेषु क्रियाया विषये भेदः अस्ति. सिद्धा क्रिया साध्या क्रिया इति, क्रियान्तराकाङ्क्षानुत्थापत्तावच्छेदकत्वं तत्र साध्यत्वमिति. अतः तिङन्तपदबोध्यं भवति साध्या क्रिया. घयादिप्रत्ययबोध्यं यद्भवति तत्र सिद्धा क्रिया. तदेव लिखितम् अस्ति, घयादि साध्य सिद्ध वा वस्तु यस्तस्य स घयादि निबन्धनम्. अतः घञ् प्रत्ययस्य प्रयोगः सिद्धावस्था क्रिया द्योतनाय क्रियते इति. पाकः पच धातुः वर्तते, तत्र घञ् प्रत्ययः क्रियते चेत् तदा घञ् इत्यत्र यकारस्य अनुबन्धत्वात् घकारस्य च अनुबन्धत्वात् तत्र चजो कुघ्रण्यतो इति सूत्रेण तत्र कुत्वं भवति, तेन पाकः इति रूपं जायते. यद्यपि सर्वेषां प्रयोगानां साधनम् अल्पे एव काले तत्र कष्टकरं भवति, तथापि प्रयते यत् केषाञ्चित् रूपं सिद्धं भवेदिति. इदानीं चर्चा कृते, परञ्च एतद् ध्यातव्यं सर्वत्र तत्र ण्यत् प्रत्यये क्रियमाणे कुत्वं भवत्येव आवश्यकं नास्ति, क्वचित् कुत्वं नापि भवति. यथा यज् धातु, याच धातु वर्तते, ऋच धातु वर्तते, प्रोपसर्ग वच धातु वर्तते, अत्र कुत्वं न भवति ण्य प्रत्यये कृतेपि. अत एव याज्यमिति प्रयोगः, याच्यमिति प्रयोगः, प्रवाच्यमिति प्रयोगः, अर्च्यमिति प्रयोगः भवति. अत्र ण्यत् प्रत्यये कृतेपि तत् न भवति. वचो अशब्दसंज्ञायाम् अत्रापि कुत्वं न भवति, परञ्च शब्दसंज्ञा यदि स्यात् तदा कुत्वं स्यादेव, यथा वाक्यम् एक्तिङ् वाक्यम्. अत्र शब्दसंज्ञा अर्थ वाक्यमिति संज्ञा वर्तते, अतः तत्र कुत्वं करिष्यते.
यदि अशब्द संज्ञा अस्ति चेत् पुत्रं न अतः ऋत् प्रत्ययकृते क्वचित् पुत्रं विधीयते क्वचित् पुत्रं न विधीयते यथा तत्र भुज धातु वर्तते भोग्यमिति रूपम् अपि भवति अभोज्यमिति रूपम् भवति एतच्च केचन प्रत्ययः वर्तन्ते ये भावे विशेषता क्रियते यथा मया उक्तं ल्युट् प्रत्ययः त प्रत्ययः घञ् प्रत्ययः अच् प्रत्ययस्यापि भावे प्रयोगः भवति एरच् इवर्णान्ता धातु अच् स्यात् इवर्णान्तः यः धातु भवति तदा अच् प्रत्ययः भावे अर्थे क्रियते जयः जयः ऋतुरप् ऋदन्तः या धातु उवर्णान्तः या धातु तस्मात् अप्रत्ययः क्रियते यथा ग्रीनिगरणे धातु वर्तते अप् क्रियते गरः ओ यु उवर्णान्तः धातु क्रियते अप् क्रियते तदा यवः पवः मवः इति एते भावार्थकाः प्रत्ययाः सन्ति परञ्च कर्त्यर्थकाः ये विशेषतः प्रत्ययाः सन्ति येषां विषये मया चर्चा कर्णवुल्त्रिचौमिति एतौ प्रत्ययौ कर्त्यर्थे भवतः अतः यदि णवुल् प्रत्ययः क्रियते चेत् तदा कारकः यदि तृच् प्रत्ययः क्रियते चेत् तदा तत्र भवति कर्ता स्त्री प्रत्ययः यदि क्रियते चेत् तदा तत्र णवुलस्य कारिका इति यतो ता प्रत्ययः क्रियते चेत् तदा प्रत्ययस्तात् तात् पूर्वस्याप्यादाप्यसुपः इति सूत्रेण ककारात् पूर्ववर्तिना अकारस्य इत्त्वं जायते तेन कारिका इति तत्र स्त्री प्रत्ययस्य प्रयोगः आचार्य विश्वकान्त पाण्डे महोदयेन उक्तमेव मया श्रुतमेव तेन भवति परञ्च यदि कर्तृशब्दः अस्ति चेत् तत्र उवितश्च इति सूत्रेण ङी प्रत्ययो भवति तणवुल् तृचौ एतौ प्रत्ययौ कर्तृसंज्ञको अस्त्येव कर्तृसंज्ञका तवतु प्रत्ययः मया प्रोक्त एव एवमेव कर्तृसंज्ञता कदाचित् टो प्रत्ययः भवति चरेष्टः तत्र अधिकरणे उपपदे धातु चर धातु टः प्रत्ययो भवति वने चरः कुरुचरः रात्रिञ्चरः अत्र ट प्रत्ययः अस्ति ट प्रत्ययस्य अन्यत्रापि उल्लेखः तत्र कृतो अस्ति यथा च उदाहरणार्थं ट प्रत्ययस्य उदाहरणमस्ति क्रियो हेतु ताच्छिल्यानुलोम्येषु तत्र हेतु अर्थे ताच्छिल्य अर्थे आनुलोम्य अर्थे क्रियधातु ट प्रत्ययः भवति यशस्करी विद्या तत्रैव श्राद्धकरः वचनकरः एवमेव ड प्रत्ययः अपि कर्तरि अर्थे भवति यथा सप्तम्यां जनेरडः तत्राधिकरणे कारके उपपदे तत्र कर्तरि अर्थे ड प्रत्ययः भवति यथा सरसिजं सरोजम् इति एवमेव खच् प्रत्ययः भवति प्रियवशे वदः खच् तत्र प्रियशब्दस्य वश् शब्द उपपदे वद उपपदे वद धातु खच् प्रत्ययः भवति यथा प्रियं वदः वशं वदः एवमेव कदाचित् तत्र युच् प्रत्ययः भवति युच् प्रत्ययः कर्तरि अर्थे कदाचित् न भवति कर्तरि अर्थे प्रयोगः भविष्यति युच् प्रत्ययः भावे अर्थे भवति आतो युच् आकारन्तः यः धातु भवति तस्मात् युच् प्रत्ययः क्रियते यच् पानः सुपानः इति ण्यासस्रन्थ यदि ण्यन्तः स्यात् स्रन्थ धातुः स्यात् तस्मादपि युच् प्रत्ययः भावे अर्थे क्रियते चेत् अतः युच् प्रत्यये यु इति अवशिष्यते परञ्च युच् प्रत्यये कृते स्त्रीलिङ्गे प्रयोगः ल्यु प्रत्ययः कर्तरि अर्थे क्रियते तदा तस्य पुल्लिङ्गः प्रियते नन्दनः णिनि प्रत्ययः क्रियते चेत् यथा च सुप्यजातौ निनिस्ताच्छिल्ये अत्र ताच्छिल्य अधिकः अर्थः स्यात् कर्तरि ताच्छिल्यभावः अधिकः स्यात् तदा निनि प्रत्ययः भवति उष्णं भुङ्क्ते न उष्णं भुङ्क्ते तच्छीलः उष्ण पदार्थभोजनस्य यस्य स्वभावः वर्तते कश्चित् एतादृशः जनः भवति तस्य पार्श्वे यदि शीतं भोजनं दीयते चेत् तदा सः कुपितो जायते यतो हि सः उष्णभोजी वर्तते कदाचित् कश्चित् एतादृशोऽपि जनः भवति यः शीतभोजी भवति शीतं भुङ्क्ते तच्छीलः शीतभोजी वर्तते इति अतः नन्दीग्रही पचादिभ्यो लुण्य च इति सूत्रेण कर्तरि अर्थे ल्यु णिनि अच् प्रत्ययः अच् प्रत्ययः तत्र उत्तमति पचतीति पचा इति
इत्थञ्च कृदन्त प्रकरणेषु अनेके एतादृशाः प्रत्ययाः सन्ति येषां प्रत्ययानां प्रयोगः कदाचित् कर्तरि अर्थे क्रियते, कदाचित् कर्मणि अर्थे क्रियते, कदाचित् भावे अर्थे प्रयुज्यते। अतः येषां कृते कृत्य प्रत्ययस्य सामान्यतया ज्ञानं नास्ति चेत् तदा तेषां छात्राणां कृते वाक्यप्रयोगे महान् कष्टः भवति। अतः छात्रैः विशेषतः ध्यातव्यं यत् एतेषां प्रत्ययानाम् अभ्यासः नूतनतया कर्तव्यः। अस्माकं गुरुजनाः उपस्थिताः सन्ति, येषां सम्मुखे यदा प्रातः बाल्यकाले आवेदनं यदा लिख्यते स्म तदा अनेकाः त्रुटयः भवन्ति स्म, तेषां पुनः पुनः त्रुटिकरणेन समाधानं जायते। उपायः शिक्षमाणानां बालानां चोपलालना असत्ये वर्तमनि स्थित्वा ततः सम्यक् मनीयते इति। अतः इदानीं भवन्तः सर्वेपि मां श्रुतवन्तः, कृतकृत्यः जातः अस्ति, अतः एकहोरात्मकः कालः आसीत्, अन्येपि जनाः उपस्थिताः सन्ति, कदाचित् एतेषामपि आसिः लभ्ये। एतदर्थं स्वकीयां वाचम् अत्रैव अहं विषयं सर्वेभ्यः सादरं सश्रद्धं स्वकीयां प्रणतिं समर्प्य स्वकीयं वाचम् अत्रैव विषयं। धन्यवादः। बहु शोभनं प्रियव्रत, बहु शोभनं, बहु शोभनं, अतिशोभनम्, अतिशोभनम्, अतिशोभन उपस्थापनं भवदीयमिदं। सरलया रीत्या, सरलया भाषया तदैव तावत् उपस्थापयितुं शक्यते यदा विषयः परिपक्वः भवति। यदा गति गहना भवति तदा तु सामान्यजनाः वक्तुं न पारयन्ति। यद्यपि धर्मस्य गति गहना भवति। अस्तु प्रियव्रत चालयतु। श्रूयते सम्यक्, ध्वनि क्लेशः भवति। सर्वे अन्म्यूट् कुर्वन्तु, म्यूट् कुर्वन्तु, तदनन्तरं श्रवणं सुकरं स्यात्। एवं यद्यपि विषयोऽयं जटिलो वर्तते तथापि शब्दपारावारसन्तरणचतुराः अमि आचार्याः तत्र सिद्धहस्ता कथं सूत्ररूपेण निखिलमपि विषयं ये अल्पीयसा कालेन समाहरणीयः इति ते नूनं सम्यक् जानन्ति। यथा आचार्यैः उक्तं यदा विषयः परिपक्वः भवति तदा उपस्थापनेऽपि सौकर्यं भवति। अतः तादृशाः अमि आचार्याः अस्माकं प्रार्थनां पुरदीकृत्य अत्र समागता आसन् इति कृत्वा तेभ्यः आचार्येभ्यः नमोवाकं प्रशासे। सम्प्रति सकालः समुत्पन्नः, इदानीम् अहं महानयं समयः व्यतीत व्यतीतः तत्र अहं कार्तज्ञं विनिवेदयितुम् आचार्यान् सत्यनारायण आचार्यवर्यान् अभ्यर्थये। नमः सभायै। महतः प्रमोदस्य अयम् अवसरः अस्ति यत् व्यासस्त्री सपदिप व्याख्यानमालायाः सन्दर्भे अद्य व्याकरणशास्त्रम् अधिकृत्य कृदन्तप्रकरणम् अधिकृत्य अस्माकं चर्चा प्राचलत्। अस्मिन् सन्दर्भे समामर्यादापुरस्सरम् आदौ अस्माकं व्यासश्रीपरिवारस्य ये सन्ति प्रमुखाः मार्गदर्शकाः तेभ्यः आचार्यप्रवरेभ्यः महामहोपाध्यायेभ्यः महाकविभ्यः प्रोफेसर हरेकृष्णसतपतिमहोदयेभ्यः प्रणतिपुरस्सरम् अकृतज्ञतां निवेदयामि। अस्माकं प्रार्थनाम् अङ्गीकृत्य सुदूर जयपुरनगरात् केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरात् ये खलु आचार्याः वैयाकरणाः तत्र सुनुन्मणयः भवन्ति श्रीधरमिश्रमहोदयाः, तैः सह बहुषु सन्दर्भेषु अस्माभिः शैक्षणिकं कार्यं कृतम्। अद्य ते मधुरया वाचा व्याख्यानम् उपस्थापितवन्तः इति तेषां कृते अहं हार्दं हार्दं कार्तज्ञं निवेदयामि। एकमात्र लाघवेन कुत्र शमम् अन्यन्ते व्याकरणाः इति न्यायेन अत्र व्यासश्रीपरिवारस्य ये सदस्याः संयुक्ताः सन्ति, ये च श्रोतारः सन्ति, ये च गुरुजनाः सन्ति, तत्र भवद्भ्यः सर्वेभ्यः एकेन वाक्येन हार्दं हार्दं कार्तज्ञं विनिवेदयन् विरमामि विस्तरात्। जयतु संस्कृतं,
जयतु व्यासस्य परिवारः नमो नमः। आचार्येभ्यो वयं कर्तव्यं व्याहरामः। सम्प्रति शान्तिमन्त्रेण इयं सभा अवसीयते। ततः पूर्वं षडङ्गिवर्याः अग्रिमस्य रविवासरस्य विषयः वक्तारं च उद्घोषयन्ति तानहम् अनुरुन्धे। षडङ्गिवर्याः अस्तु मन्याः भवताम् आशीर्वादेन कार्यक्रमोऽयं चलति। आगामिनि भानुवासरे पुनश्च एकं दुरूहं विषयम् उल्लिखित्य परिचालोचना भविष्यति। तत्र दिल्लीस्थः परमानन्द झा महोदयः समागमिष्यन्ति अस्माकं पुरस्तात्। तद्धित प्रत्यय विमर्श अमुं विषयम् आधारीकृत्य भवतां पुरस्तात् स्वकीयं व्याख्यानम् उपस्थापयिष्यन्ति। सर्वेभ्यः अनुरोधः, सर्वे अवश्यं योगदानं कृत्वा अस्मान् प्रोत्साहयन्तु। अस्य यूट्यूब् लाइव अपि इदानीं चलति, परवर्तिनि काले अपि यूट्यूब् मध्ये अस्य प्रसारणं भविष्यति। आचार्याणां मुखारविन्दात् एतादृशं दुरूहं तत्त्वं निर्गच्छति, अतः दुरूहतत्त्वानां संरक्षणार्थम् अस्माभिः योजना अपि कृता सत्पथि महोदयानां निर्देशेन। एतेषां सर्वेषां व्याख्यानानां सङ्कलनं भविष्यति, अतः अहम् आचार्यान् श्रीधर मिश्र महोदयान् अनुरुन्धे अस्य व्याख्यानस्य लेखः यदि अस्मभ्यं दास्यन्ति तर्हि छात्राणाम् अस्माकं सर्वेषामेव उपकारः स्यात्। अस्माकं वारं वारम् अनुरोधः, मन्याः अवश्यमेव मासाभ्यन्तरे लेखं प्रस्तूय प्रयच्छन्तु। अस्तु इदानीं मोबैल् मध्ये लिखितम् अस्ति, तद् यथाशीघ्रं प्रेषयिष्यामि। आमामां प्रेषयन्तु, चिन्ता नास्ति, यतोहि इदानीं तु अस्माभिः श्रुतं परवर्ति भविष्यत् संस्कृतरक्षकाः आगच्छन्ति, भविष्यत् प्रजानामपि कुशलं भविष्यति तद् विचिन्त्य आचार्याणाम् अयमेव निर्देशः, केवलं निर्देशं परिपालयामि अहं। अस्तु अस्तु तर्हि इदानीं अहं तु अनुरुन्धे। नाउ आई रिक्वेस्ट अवर डायरेक्टर सर डॉक्टर उमाकांत पंडाजी उमाकांत शांतिपाठमंत्रार्थम अहम अनुरुन्धे अस्माकं निर्देशकाः सन्ति उमाकांत पंडावर्य। ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति आप शांति ओ सदय शांति वनस्पत शांति विश्व देवा शांति ब्रह्मा शांति सर्व शांति शांति देव शांति सामा